ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तपुल्लिङ्गप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 19 पाठः गतपाठः प्रवृत्तः। तस्मिन् 19 पाठे तत्र आदौ तावत् नलोपस्वरसंज्ञातुकविधिषु इत्यस्मिन् सूत्रे स्वरादयः विधयः नाम सुविधेः उदाहरणं तु प्रकृते प्रचलत्येव। स्वरादयः विधयः ये भवन्ति अथवा परिगणिताः ये सन्ति तेषामपि एकैकम् उदाहरणं व्याख्यातुः रीत्या व्याख्यातुः उपस्थापनरीत्या अस्माभिः तत्र दृष्टम्। तेषाम् उदाहरणानां च सङ्गतिः तत्र कृता, अवगमनं कृतम्। तेषु च नलोपस्य असिद्धत्वस्य कारणं प्रयोजनं सर्वं सूक्ष्मतया दृष्टम्। स्वरविधौ पञ्चार्मं, संज्ञाविधौ दण्डिदत्तौ दत्तदण्डिनौ, ततश्च तत्र कृतितुकविधौ वृत्रहभ्यां वृत्रहभिः इत्यादीनि उदाहरणानि तत्र दृष्टानि। भाष्ये तु तावत् प्रकृतसूत्रे तुविधौ कृति इति वक्तव्यस्य अपेक्षा नास्ति। तस्य तु प्रकारान्तरेण सन्निपातपरिभाषमाश्रित्यापि निवृत्तिः सम्भवति। अतः तुविधिः ग्रहणं प्रत्याख्यातं वर्तते इति व्याख्यायां भाष्यस्य पक्षान् स्वीकृत्य किञ भाष्ये तत्र अन्याश्च पक्षान् तत्र उपस्थाप्य तेषां निरासपूर्वकम् अस्माभिः भाष्यकारस्य एव मतं तत्र स्वीकृत्य प्रवृत्तम्। ततः तत्र प्रतिदिवन् इति शब्दः अन्यः कश्चन नकारान्तः प्रति उपसर्गपूर्वक दिव इति धातोः कनिन् प्रत्ययान्तः सिद्ध्यति इति तस्मिन् विषये अपि वयं तत्र पठितवन्तः, पठितुम् आरब्धवन्तः, पठन्तश्च स्मः। तत्र सुटिपरतः तु राजन् शब्दवदेव रूपाणि भवन्ति। भविषये अल्लोपः तत्र भवति, नाम भत्वं क्व भवति यदा परतः तत्र अजादिः विभक्तिः भवति। स्वादिषु कश्चन अजादिः परतः भवति। तदा तत्र विशेषः कश्चन पठितः हलिच इति। तस्य सूत्रस्य अर्थः दृष्टः। रेफवान्तस्य धातोः उपधायाः इकः दीर्घः स्यात् हलि इति। सम्यक्। ततः प्रतिदिव् न आ अथवा प्रतिदिव् न अस् नाम शसः अस्य यदा परतः भवति तदा तस्य उपधायाः नाम वकारान्तस्य उपधायाः नाम वकारान्तस्य धातोः उपधायाः इकः अर्थात् प्रकृते विद्यमानस्य इकारस्य दीर्घः अस्माभिः दृष्टः। तस्मात् प्रतिदीव्नः इति प्रयोगः अग्रे वक्ष्यते इति श्रुतम्, अथवा तस्य विधानमत्र किञ्चित् सामान्येन कृतम्। तत्रैव कश्चन पक्षः दृष्टः यद्भोः अत्र स्थानिवद्भावेन अकारव्यवधानं स्यात्, नाम लोपः स्थानिवद्भावं प्राप्नुयात्, अकारः मध्ये लभ्येत। तर्हि अकारव्यवधानकारणात् तत्र
हलिच इत्यस्य प्रवृत्तिः न स्यात् हलप्रगत्वाभावात् इति चेत् तत्र उक्तं दीर्घविधौ तु अल्विधौ स्थानिवद्भावस्य निषेधः भवति खलु न पदान्तद्विर्वचनवरेयलोपस्वरसवर्णानुस्वारदीर्घचश्चर्विधिषु इत्युक्तत्वात् एवं किल ततः पुनः तत्र पक्षः आक्षेपः आरब्धः स च आक्षेपः गतपाठस्य अन्तिमासु पङ्क्तिषु अस्माभिः दृष्टः नाम अस्माकं क्रमे गतपाठस्य अन्तिमाः पङ्क्तयः पाठस्य च इत्थम् आसन् इमाः तत्र उक्तं नन्वेवमपि भसंज्ञापेक्षस्य अल्लोपस्य बहिर्भूतप्रत्ययापेक्षत्वेन बहिरङ्गतया अन्तरङ्गे दीर्घे कर्तव्ये असिद्धत्वात् अकारेण व्यवधानात् हल्प्रगत्वाभावात् कथमिह दीर्घः इत्यतः बहिरङ्गेति इति समीचीनम् उक्तमेव स च विचारः अस्माभिः पूर्वं राज्ञः द्वितीया बहुवचनसाधनवेलायां पूर्वं पठित एव तदेव मूलेपि अत्र उक्तं बहिरङ्गपरिभाषया तु उक्तन्यायेन न प्रवर्तते अर्थात् न्यायः कः उक्तः यथोद्देशपक्षे नाम यथोद्देशपक्षमाश्रित्य यथोद्देशपक्षे साष्ठीं परिभाषां प्रतिश्चुत्वस्य असिद्धतया अन्तरङ्गाभावे परिभाषायाः अप्रवृत्तेः जन्योर्ज्ञः राज्ञः राज्ञा इति पूर्वं पठितं खलु तद्वत् अत्रापि सम्यक् इति एतावान् विचारः तत्र अस्माभिः गते पाठे व्यधायि कृतः अधुना वयं हलन्तपुंलिङ्गप्रकरणस्यास्य 20तमं पाठम् आरभामहे 20तमस्य अथवा 20स्य पाठस्य तत्र अस्माकं क्रमे भवत्यधुना आरम्भः समीचीनं तत्र तदेव तस्मिन्नेव विषये कथयति यथोद्देशपक्षे साष्ठीं परिभाषां साष्ठीं परिभाषां प्रति श्चुत्वस्य असिद्धतया अन्तरङ्गाभावे परिभाषायाः अप्रवृत्तेः इति राजन् शब्दोक्तन्यायेन नाम राजन् शब्दसन्दर्भे उक्तः अयं न्यायः दीर्घस्य असिद्धतया नाम प्रकृते साष्ठीं परिभाषां प्रति एवं खलु अस्य दीर्घस्य असिद्धत्वं भवति एवं खलु यतोहि त्रिपादी अस्ति एषः अथवा अयं दीर्घः त्रैपादिकः हलिचा पश्यन्तु अष्टमाध्यायस्य द्वितीयपादस्य सप्तसप्ततं सूत्रमिदम् एवं खलु अतः पूर्वं मूले यः न्यायः उक्तः तत्र श्चुत्वस्य असिद्धतया इत्युक्तं खलु प्रकृतिदीर्घस्य असिद्धतया इति वक्तव्यं तदेव च उक्तवान् अस्ति व्याख्याता दीर्घस्य असिद्धतया तद्विषये असिद्धं बहिरङ्गमन्तरङ्गमिति परिभाषा न प्रवर्तते इति भावः नाम अस्याः परिभाषायाः प्रकृते प्रवृत्तिरेव न भवति इति एवं खलु अतः कुतः अल्लोपो नः असिद्धः न सः सिद्ध एव कार्यकालपक्षस्तु लक्ष्यानुरोधेन न प्रवर्तते इति सर्वोऽपि विचारः तद्वदेव यः विचारः अस्माभिः पूर्वं विहितः अतः प्रतिदीव्नः द्वितीया बहुवचने किं भवति प्रतिदीव्नः द्वितीयातः पूर्वमत्र सम्बोधनमपि खलु वक्तव्यं हे प्रतिदिवन् हे प्रतिदिवानो हे प्रतिदिवानः राजन् शब्दवदेव इति भावः नङि सम्बुद्ध्योः इत्यस्य प्रवृत्त्या न लोपः प्रातिपदिकान्तस्य इत्यस्य अप्रवृत्तिः तत्र बोद्धव्या इति भावः सम्यक् अग्रे उच्यते कथयति न भकूर्च्छुराम् इति एकं सूत्रम् इति निषेधस्तु वान्तस्य अभत्वान्नेति भावः
तस्मिन्नेव क्रमे अग्रे कश्चन निषेधोऽपि उक्तः वर्तते दीर्घस्य। भस्य कुर्छुरोः उपधायाश्च दीर्घो न स्यात् धुर्यः धौरेयः इति तत्र उदाह्रियते। एवं किल भस्य कुर्छुरोः रेफवकारान्तस्य भस्य कुर् छुर् इत्येतयोः दीर्घो न भवति इत्यत्र उच्यते। कथयति इति निषेधस्तु वान्तस्य अभत्वात् नेति भावः। न वान्तं यद् वर्तते प्रकृते तस्य अभत्वात् एवं किल किं सम्बद्धम् एतेन उच्यमानं वर्तते नाम प्रतिदीवनः इत्यत्रैव किल उच्यमानं वर्तते। परन्तु प्रतिदीवनः इत्यत्र न भकूर्छुराम् इत्यस्य निषेधस्य प्रवृत्तिः अत्र भवति वा? न भवति खलु। कथयति वान्तस्य अभत्वा वान्तस्य अभत्वात् न इति भावः। तर्हि प्रतिदीवु सत्यं प्रकृते न भकूर्छुराम् इत्यस्य प्रवृत्त्यर्थं तत्र भत्वं खलु अपेक्षितं। किमुच्यते? रेफवान्तस्य भस्य कुर्छुर् इत्येतयोः च कुर्छुर् इति अपेक्षितमिति नास्ति। तेषाम् उदाहरणानि अन्यानि धुरं धुरि धुर्यः छुर्यात् इत्यादीनि तानि भिन्नानि उदाहरणानि। परन्तु रेफवकारान्तस्य भस्य इत्युच्यते। तर्हि रेफवकारान्तस्य प्रकृते वान्तः यः भागः तस्य तु भत्वं नास्ति एव भोः। प्रकृते तु कनिन्नन्तस्य भत्वं वर्तते वा न वा? सम्यक्तया न भुकुर्छुराम् इत्यस्य सूत्रस्य अर्थः बुद्धौ स्थापितश्चेत् एषा पङ्क्तिः अवगम्यते। नाम भत्वं तस्मै अपेक्षितं। तत्रापि कस्य रेफान्तस्य वान्तस्य वा? प्रकृते तु वान्तः यः भागः वर्तते प्रतिदिवन् वान्तस्य अत्र भत्वं नास्ति। परन्तु कनिन् प्रत्ययान्तस्य भत्वं वर्तते। कुतः? शस्परतः वर्तते अथवा अजादिविभक्तिः परतः भवति यदा तदा। एवं खलु। अतः तेन प्रकृते निषेधः नाम हलिच इत्यस्य दीर्घस्य निषेधः स्यात् इति तु न शङ्कनीयं। सः निषेधस्तु अत्र न प्रवर्तते। आम्, यदि वान्तः एव अयं शब्दः स्यात् तदा तु अस्तु अङ्गीकर्तुं शक्यते स्म। परन्तु वान्तत्वं नास्ति। एवं किल वान्तत्वं तु नास्ति। कनिन्नन्तत्वं वर्तते नाम नकारान्तत्वं वर्तते इति भावः। एवं किल। ततः इत्यादि मूले उक्तम् इत्यादि नाम तृतीयाविभक्तेः एकवचने तदेव हलि च सर्वत्र अजादिविभक्तिः यत्र परतः वर्तते तत्र सर्वत्रापि अस्माभिः हलि च इत्यस्य प्रवृत्तिः दर्शनीया। तर्हि तृतीया प्रतिदीवना इति एकं रूपं मूले दत्तं वर्तते। द्विवचने प्रतिदिवभ्यां राजभ्याम् इत्यनेन अत्र दीर्घो न भविष्यति यतः भत्वं नास्ति। एवं किल हलि च इत्यस्य कृते रेफवान्तस्य धातोः उपधायाः इकः दीर्घः स्यात् हलि इत्युक्तम्। भविषये तर्हि रेफवान्तस्य धातोः उपधायाः दीर्घः स्यात् हलि प्रकृते भत्वं नाम सत्यं तत्र अल्लोपो नः इत्यस्य कृते भत्वं खलु अपेक्षितं भवति। एवं किल हलि च इत्यस्य कृते भत्वस्य अपेक्षा नास्ति चेदपि अल्लोपो नः इत्यस्य यावता प्रवृत्तिः न स्यात् तावता तत्र एतस्य हलि च इत्यस्य प्रवृत्तिः स्यात् वा? न खलु। यतोहि यावता अयम् अकारः न लुप्तः तावता तत्र हलपरकत्वं न लभ्यते। हलपरकत्वं यावता न लभ्यते तावता
तत्र उपधादीर्घोऽपि न सम्भवति। अतः परम्परया भत्वेन सम्बन्धः वर्तते अस्य कस्य हलि च इत्यस्य। सम्यक्। अल्लोपो नः इत्यस्य च भ्यामादौ अथवा हलादिः विभक्तिः यदा परतः भवति तदा प्रवृत्तिः न भवति। अतः तदा तु तत्र प्रतिदिवभ्याम् इत्येव वक्तव्यं, बहुवचने प्रतिदिवभिः। चतुर्थीविभक्तेः एकवचनस्य रूपं व्याख्यात्रा तत्र प्रस्तूयते। प्रतिदीवने, सम्यक्, अत्र हलि च भविष्यति। द्विवचने प्रतिदिवभ्यां, बहुवचने प्रतिदिवभ्यः। पञ्चमीविभक्तेः एकवचनस्य रूपं प्रदत्तं प्रतिदीवनः, अत्र हलि च भविष्यति। द्विवचने प्रतिदिवभ्यां, बहुवचने च तत्र दिवः एवं रीत्या भविष्यति। तदेव षष्ठ्याः एकवचनस्य रूपं प्रतिदीवनः, द्विवचनस्यापि रूपं दत्तं वर्तते प्रतिदीव्नोः इति। एवं खलु, प्रतिदीव्नः प्रतिदीव्नोः प्रतिदीव्नां। यतोहि सर्वत्रापि अजादिविभक्तिः परतः भवति, अतः अल्लोपो नः इत्यस्य विषयः भवति इति कृत्वा प्रकृते तत्र हलि च इत्यस्यापि प्रवृत्तिः भवत्येव। अतः प्रतिदीवनः प्रतिदीव्नोः प्रतिदीव्नाम् एवं रीत्या। सप्तमी एकवचने तु तदेव विभाषाज्ञेष्योः इत्यस्य प्रवृत्तिः भविष्यति। तर्हि यस्मिन् पक्षे लोपः भविष्यति तस्मिन् पक्षे हलि च। प्रतिदीवनि यस्मिन् पक्षे विभाषाज्ञेष्योः इत्यनेन यस्मिन् पक्षे लोपः न भवति तत्र तु प्रतिदिवनि राजनि इति वत् प्रतिदिवनि इति च प्रयोगः तत्र भवति। सम्यक्। द्विवचने प्रतिदीव्नोः इति च प्रयोगः भवति ओसि परतः। सप्तमी द्विवचने इति भावः। बहुवचने तु राजसु इति वत् प्रतिदिवसु इति प्रयोगः भवति। एवं किल। अग्रे कथयति ग्रन्थकारः, भ्यामादौ हलि राजवदित्यर्थः इति। नाम भ्यामादौ हलि नाम भ्यामादयः यदा हलादयः परतः भवन्ति तदा राजवत् एव रूपाणि भवन्ति, तानि च अस्माभिः अनुपदम् उक्तान्येव इति। प्रतिदिवन् इत्यस्मिन् शब्दे यः विशेषः आसीत् तद् विशेषसन्दर्भे उक्तवान् हलि च इति सूत्रमपि एतेन पठितम् अभूत्। अग्रे असकृत् अनेकस्मिन् प्रकरणे हलि च इत्यस्य सूत्रस्य आवश्यकता भविष्यति। अस्तु, अग्रे कथयति, यज्वन् शब्दः सुटिराजवदि इत्याह यज्वेति। यज्वन् इति कश्चन शब्दः। तदेव अत्र यजधातुः भवति। देवपूजासङ्गतिकरणदानेषु सुयजोर्ङ्वनिप् इति सूत्रं कृत्सु एकं पठिष्यते, तेन ङ्वनिप् प्रत्ययः भवति। कः? ङ्वनिप्, तस्य वन् अवशिष्यते। यज्वन् यज्वन् एवं रीत्या सिद्धः भवति अयं शब्दः। नाम कृदन्त एव अयमपि शब्दः, नकारान्तः। कथयति सुटिराजवत् इति। अतः यज्वा इति मूले उक्तवान् वा? सत्यम् उक्तवान् खलु। यज्वा यज्वानो यज्वानः, यज्वानं यज्वानौ इति। सुटि परतः राजन् शब्दवदेव रूपाणि अन्या प्रक्रिया अपि सूत्रसम्बन्धिनी राजन् शब्दवदेव भवति। शसि अल्लोपे प्राप्ते, नाम शसि परतः अल्लोपो नः इति प्राप्तः भवति। परन्तु सः अल्लोपः अत्र नापेक्षितः। यतोहि अल्लोपे सति तर्हि यज्व्नः इति अनिष्टं रूपं भवति द्वितीया बहुवचने अथवा अजादौ परतः। प्रयोगस्तु अपेक्षितः यज्वनः, स च तदैव लप्स्यते यदा अल्लोपो नः इत्यस्य प्रवृत्तिः न स्यात्।
एवं खलु। अतः तत्र तदेव नाम प्रकृते अल्लोपः न स्यात्, अल्लोपस्य निषेधः स्यात्, अल्लोपः न प्रवर्तेत एव, तदर्थम् अल्लोपस्य निषेधविधायकं सूत्रं वर्तते न संयोगाद्वमन्तात् इति। सूत्रस्य पदपरिचयः प्राप्तव्यः। न इति अव्ययपदं भवति, संयोगात् इति पञ्चम्यन्तं भवति, पञ्चमी विभक्तेः एकवचनान्तं भवति। वमन्तात् इति च पञ्चम्यन्तं भवति, पञ्चमी विभक्तेः एकवचनान्तं भवति। सम्यक्। प्रकृते तदेव वमन्तात् इत्यत्र विग्रहः ज्ञेयः। व्याख्याता कथयन्नस्ति, विग्रहं पश्यन्तु। वश्च मच वमौ अन्तौ यस्य इति विग्रहः, नाम वमौ अन्तौ यस्य। इतरेतरयोगगर्भबहुव्रीहिसमासः अत्र भवति। वमन्तौ अथवा वमान्तात्, तस्मात् वमान्तात् इति। तस्मात् कस्मात्? वमौ अन्तौ यस्य, तस्मात् कथयति अल्लोपो नः इत्यनुवर्तते, नाम तस्य अनुवर्तनं वर्तते। तदाह वकारस्येति मूले पश्यन्तु। वकारमकारान्तसंयोगात् परस्य, नाम कश्चन शब्दः अपेक्षितः, तस्य अन्ते संयोगः अपेक्षितः, स च संयोगः तादृशः अपेक्षितः, यस्य संयोगस्य अन्ते वकारः मकारो वा स्यात्। वा न वा? वकारमकारान्तसंयोगात् परस्य, नाम वकारान्तः संयोगः मकारान्तः च यः संयोगः वर्तते, तस्मात् परस्य अनः नकारस्य लोपः न स्यात्। अनः यः नकारः वर्तते तस्य लोपः न भवति इति सूत्रस्य अर्थः। एवं किल? ततः कथयति अन्तग्रहणं स्पष्टार्थं, नाम सूत्रार्थस्तु दृष्टः, उदाहरणेपि सङ्गतिः करिष्यते। अन्तग्रहणं स्पष्टार्थं वमयोः संयोगविशेषणत्वादेव तदन्तलाभात्। एवं खलु? न संयोगात् वमः इति कथयेत् चेदपि पर्याप्तम्। एवं खलु? संयोगविशेषणत्वादेव तदन्तविधिः उपस्थितः भविष्यति, तदन्तयुक्तः अर्थः च उपलब्धो भविष्यति। एवं खलु? तर्हि यज्वनः पश्यन्तु। यज्वन् शब्दः वर्तते, शस्परतः वर्तते। यज्वन् इत्यत्र यस्य अकारस्य लोपस्य प्राप्तिः जाता वर्तते अल्लोपो नः इत्यनेन, सः तादृशात् संयोगात् परतः वर्तते यः संयोगः वकारान्तः वर्तते। वयं पश्यन्तः स्मः यज्वन् इति शब्दे जकारवकारयोः संयोगः वर्तते। अतः वकारान्तात् संयोगात् परतः अयम् अकारः वर्तते। अतः सूत्रार्थः यः अस्माभिः ज्ञातः सः अत्र सङ्घटते चेत् अत्र अल्लोपः न भवति। वा न वा? अतः यज्व एतदनन्तरं यः अकारः सः तथैव तिष्ठति। यज्वन् शसः अस् अवशिष्यते। यज्वनस् सस्य रुत्वे विसर्गे सति यज्वनः इति प्रयोगः तत्र भवति सिद्धः। सम्यक्। ततः यज्वना
यज्वभ्याम् इत्यादि। तृतीयाविभक्तेः एकवचने उदाहरणं यज्वना तदेव किमपि नास्ति, नाम टाप् प्रत्ययः अत्र योजनीयः तावदेव। परन्तु सत्यं, सम्यक् सम्बोधनस्य रूपं न उक्तं, प्रथमायाः सविधे एव तदपि वक्तव्यं। हे यज्वन्, हे यज्वानो, हे यज्वानः, राजन् वदेव, विशेषो नास्ति। तर्हि तृतीया एकवचने यज्वना, द्विवचने यज्वभ्यां न लोपः भविष्यति। एकवचने तु न लोपो न भवति। कुतः? भत्वात् पदत्वाभावः, अतः। बहुवचने यज्वभिः इति प्रयोगः। चतुर्थी विभक्तेः एकवचने यज्वने इति भवति। ङे प्रत्ययस्य ए अवशिष्यते, यज्वन् ए, यज्वने। द्विवचने यज्वभ्यां, बहुवचने यज्वभिः इति क्षन्तव्यः, बहुवचने यज्वभ्यः इति। तदेव व्याख्याता कथयति इत्यादि इति, मूले उक्तं खलु इत्यादि इति, नाम अन्यानि अपि रूपाणि एवमेव अत्र ज्ञातव्यानि। पञ्चम्याः एकवचनस्य रूपं दत्तवान् अस्ति व्याख्याता यज्वनः। यज्वनः यज्वभ्यां यज्वभ्यः, षष्ठ्यामपि यज्वनः इत्येव। यज्वनः यज्वनोः, ओसि परतः यज्वनोः, आमि परतः यज्वना। सप्तम्यां यज्वनि, प्रकृते विभाषा ङेस्योः इत्यपि न प्रवर्तते। कुतः? न संयोगात् बमन्तात्। यज्वनि, यज्वनोः यज्वसु, एवं रीत्या रूपाणि अत्र भवन्ति। कथयति भ्यामादौ हलि राजवदित्यर्थः, नाम भ्यामादौ हलि परतः अत्र राजवद् रूपाणि भवन्ति इति भावः। सम्यक्। इति तु वकारान्तात् संयोगात् परतः अल्लोपो नः इति अल्लोपो नः इति न प्रवर्तते इत्यस्य उदाहरणम्। इदानीं मकारान्तात् संयोगात् परतः अपि अल्लोपो नः इत्यनेन अकारस्य लोपः न भवति इत्यस्य उदाहरणम् अधुना उपस्थापयति। तत्र कथयन् अस्ति व्याख्याता मान्तसंयोगस्योदाहरणमाह इति। मान्तसंयोगः यत्र वर्तते तस्मात् परतः अकारलोपस्य निषेधस्य उदाहरणं कथयति इति भावः। ब्रह्मणः इति। ततः पूर्वम् अत्र अन्यानि अपि रूपाणि द्रष्टव्यानि। ब्रह्मन् इति शब्दः भवति, उभयलिङ्गी भवति, पुंलिङ्गे अपि व्यवह्रियते, नपुंसकलिङ्गे अपि, क्षन्तव्यः, सत्यं, नपुंसकलिङ्गे अपि व्यवह्रियते। तत्र ब्रह्मा, ब्रह्माणो, ब्रह्माणः, ब्रह्माणं, ब्रह्माणो इति सुटी राजन् शब्दवदेव रूपाणि। शशि बहुवचने ब्रह्मणः इति प्रयोगः दत्तः, नाम तत्र अल्लोपो नः इत्यस्य प्राप्तिः भवति, परन्तु न संयोगाद्वमन्तात्। अत्र पश्यन्तु, मकारान्तः संयोगः वर्तते, हकारमकारयोः सह संयोगः, तस्मात् परतः अकारः वर्तते, सः च अकारः मान्तसंयोगपरकः, अतः अत्र अस्य अल्लोपो नः इत्यनेन लोपो न भवति। एवं खलु? अतः ब्रह्मणः इत्येव वक्तव्यम्। इतः पूर्वं सम्बोधनं तु हे ब्रह्मन्, हे ब्रह्माणो, हे ब्रह्माणः इति राजन् शब्दवदेव, नास्ति विशेषः। समीचीनम्। ब्रह्मणा तृतीयाविभक्तेः एकवचनस्य रूपं मूले प्रदत्तं। ब्रह्मणा, ब्रह्मभ्यां, ब्रह्मभिः, एवं खलु? व्याख्याता कथयति शसादावचि नाल्लोपः, शसादवचि तत्र अल्लोपः न भवति, शेषं राजवदिति भावः। एवं खलु? तर्हि चतुर्थी ब्रह्मणे, नमो ब्रह्मणे ज्येष्ठाय इति उच्यते खलु वेदे। ब्रह्मणे, ब्रह्मभ्यां, ब्रह्मभ्यः। पञ्चमी ब्रह्मणः, ब्रह्मभ्यां, ब्रह्मभ्यः। षष्ठी ब्रह्मणः, ब्रह्मणोः, ब्रह्मणां। सप्तमी ब्रह्मणि, तावदेव।
विभाषाङीष्योः इत्यपि न कुतः न संयोगाद्वमन्तात् अन्यथा ब्रह्मणि वक्तुमपि क्लेशः जायते ब्रह्मणि ब्रह्मणि इति अनिष्टं किमपि पक्षे अपि भवेत् परन्तु न संयोगाद्वमन्तात् इत्यनेन अल्लोपनिषेधः एव कृतः अतः सप्तम्यामपि एकमेव रूपं नाम नङीष्योः इत्यस्यापि सर्वात्मना निषेधः एव अतः ब्रह्मणि ब्रह्मणोः ब्रह्मसु इति च सप्तम्यां तत्र रूपं भवति एवं खलु ततः व्याख्याता कथयति आं ब्रह्मशब्दस्य विषये कथयति वेदस्तत्त्वं तपो ब्रह्मा विप्रः प्रजापतिः इत्यमरः नाम एभिः नामभिः प्रजापतिः तत्र व्यवह्रियते तस्य पर्यायशब्दाः इमे भवन्ति इति भावः समीचीनम् इति न संयोगाद्वमन्तात् इत्येतस्मिन् विषये कश्चन विशेषः अत्र उक्तः अग्रे किं कथयति पश्यामः वृत्रो नाम असुरः नाम कश्चन असुरः आसीत् तस्य नाम वृत्रः इति ततः तं हतवान् इत्यर्थे नाम वृत्रं हतवान् अर्थात् वृत्रहन् इति शब्दस्य रचना एषा आरब्धा वर्तते तस्य के विशेषाः भवितुमर्हन्ति तत्र तस्मिन् नकारान्तशब्दे के विशेषाः सन्ति इत्यस्मिन् विषये विमर्शः आरब्धः वर्तते कथयति वृत्रो नाम असुरः तं हतवान् इत्यर्थे ब्रह्मभ्रूणवृत्रेषु क्विपु इति क्विप् प्रत्ययः भवति कपाविदौ एवं खलु तत्र वस्तुतः ह्रस्वस्य पितृतुक् इत्यत्रापि अस्माभिः वृत्रहभ्यां वृत्रहभिः इत्यत्र अयं विचारः उक्तः तत्र तु सुप्सर्वसंज्ञातुकविधिषु इत्यत्र आनुषङ्गिकतया अस्यापि चिन्तनं कृतं परन्तु अधुना तु अस्य एव विषये प्राधान्येन अत्र चर्चा क्रियमाणा वर्तते तदा तु राजन् शब्दविषये चर्चा आसीत् परन्तु सिद्धान्ताः इतस्ततः तु सङ्गताः भवन्त्येव अथवा सिद्धान्ताः तत्र गत्वा उपस्थिताः भवन्त्येव इति तु विशेषः तत्र अस्ति एव राजन् विषये ये सिद्धान्ताः पठिताः तेषु केचन अत्रापि प्रवर्तन्ते एव यतः नकारान्तः शब्दः अयमपि वर्तते आम् तदपेक्षया कश्चन अतिरिक्तः विशेषः अत्र भवत्येव अस्तु कथयति ब्रह्मभ्रूणवृत्रेषु इति क्विप् कपावितौ नाम क्विपः कपौ इतौ इत्संज्ञकौ भवतः तयोः लोपः भवति अपृक्तलोपः अर्थात् वेरपृक्तस्य इत्यनेन सूत्रेण वकारस्यापि लोपो भवति सर्वलोपी अयमपि क्विप् कथयति उपपदसमासः नाम उपपदमतिङ् इति समासेषु पठिष्यते तत्रापि तत्पुरुषप्रपञ्चनसमये तत्पुरुषस्य एव भेदः कश्चन अयं पठिष्यते ततः सुबोधातु प्रातिपदिकयोः इति अमः लुक् अर्थात् वृत्रं हन्ति वृत्रं हतवान् तत्र वृत्र अम् इति अम् अस्ति खलु तस्य लुक् भवति सुबोधातु प्रातिपदिकयोः इत्यनेन अग्रे कथयति वृत्रहन् शब्दः नाम वृत्रहन् शब्दः सिद्धो भवति तस्मात् सुपुत्पत्तिः वृत्रहन् इत्यस्मात् शब्दात् सुपः उत्पत्तिः जायते इति सुप्रत्ययः भवति प्रथमाविभक्तेः एकवचने तत्र विशेषः उच्यमानः वर्तते तत्र सूत्रं वर्तते अग्रे किम् इन्हन् पूषार्यमणां शौ इत्यस्ति सूत्रं पदद्वयेन युक्तं वर्तते अर्थात् द्वे पदे अत्र वर्तेते इन्हन् पूषार्यमणाम् इति षष्ठीविभक्तेः बहुवचनान्तं पदं भवति शौ इति सप्तम्यन्तं भवति शि इत्यस्य सप्तम्यन्तं सप्तमी विभक्त्यन्तं च इदं पदं भवति समीचीनम् वयं पश्यन्तः स्मः
षष्ठाध्यायस्य षष्ठम् इदं सूत्रं भवति। षष्ठाध्यायस्य तत्र चतुर्थपादस्य 12 सूत्रं भवति। समीचीनं। प्रकृते किं किम् अनुवर्तते इति द्रष्टव्यं। व्याख्याता कथयति ढ्रलोपे पूर्वस्य दीर्घोणः इत्यतः दीर्घ इत्यनुवर्तते। नोपधायाः इत्यस्माच्च उपधायाः इति अनुवर्तते। तदाह येषामिति। आम्, येषां नाम केषां विग्रहस्तु नोक्तः मया, वदामि। भवन्तः अपि जानन्ति, तथापि औपचारिकतायै उच्यते। औपयिकः विग्रहः उच्यते। आं, तत्र नैव औपचारिकः विग्रहः उच्यते, नाम स्पष्टतायै सर्वत्र वदामः खलु, अतः। इञ्च हञ्च पूषा च, पूषा इत्यत्र पूषन् इति शब्दः भवति, नकारान्तः। अर्यमा च, अत्रापि अर्यमन् इति शब्दः भवति, अर्यमा च। इन्हन् पूषार्यमाणः तेषाम्, इन्हन् पूषार्यमणः। येषां तदेव कथयति। अतः व्याख्याता तत्र कथयति येषामिति मूलं प्रति इङ्गितं करोति। मूले अवलोक्यताम्। येषां शावेव उपधायाः दीर्घः, नान्यत्र। नाम इन्नन्ताः सन्ति ये शब्दाः, येषामन्ते इन् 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 इति श्रूयते। हन् यस्य अन्ते वर्तते, यस्य यादृशः अस्माकं सविधे लब्धः एव वर्तते, कः? वृत्रहन् इति। पूषन्, अर्यमन्, येषां सर्वेषामपि शौ एव। शिः अस्माभिः पठितः, जश्शसोः शिः, एवं खलु। सः शिः अत्र गृहीतः, निमित्तसप्तमी वर्तते। शौ एव उपधायाः दीर्घः, नाम शौ परत एव उपधायाः दीर्घः भवति, नान्यत्र, अन्यत्र तु न इति उच्यते। एवं किल। कथयति इति निषेधे प्राप्ते। नाम अस्माकं का स्थितिः वर्तते? वृत्रहन् सु। वस्तुतः लक्ष्यं किम् अपेक्षितं? नाम अस्माभिः प्रकृते रूपं किं निर्मातव्यमस्ति इति चेत् वृत्रः इति। शौच इति सूत्रानन्तरं तत् उदाहरणं पठ्यते। वृत्रः इति, वृत्रं हन्ति इति वृत्रः इति। तर्हि नाम वृत्रहन् इति हन्नन्तं वर्तते। इन्हन् पूषार्यमणां शौ इति तु कथयति यत् शौ परत एव एतेषाम् उपधायः दीर्घो भवति। अत्र तु परतः शिः नास्ति, अत्र तु परतः सुप्रत्ययः अस्माभिः स्वीकृतः वर्तते। अतः कथं वा अत्र उपधायाः दीर्घः कर्तव्यः? उपधादीर्घस्य तु निषेधः उच्यमानः वर्तते, एवं खलु। आं, शिः तु यदा परतः भवति तदा तु दीर्घः भवति। यथा बहुदण्डिन् इन्नन्तस्य एकम् उदाहरणम् अत्र चिन्तयितुं शक्नुमः, यद्यपि यथा प्रकरणं वयम् अग्रे द्रक्ष्यामः। इदं सर्वं बहुदण्डिन् इति वर्तते, तस्मात् बहुवचनं वर्तते। द्वितीया बहुवचनं वा प्रथमा बहुवचनं वा, जस् प्रत्ययः वा शस् प्रत्ययः वा, तस्य स्थाने जश्शसोः शीत्यनेन शीति आदेशो भवति। बहुदण्डिन् शि। इदानीं बहुदण्डिन् इत्यत्र इन्नन्तत्वं वर्तते इति कृत्वा दीर्घो भवति, इकारस्य दीर्घो भवति। बहुदण्डीन इ, बहुदण्डीनि इति रूपं सिद्धं भवति, एवं किल। एवमेव पूषन् इत्यस्य उदाहरणं बहुपूषाणि, अर्मन् इत्यस्य च उदाहरणं बहुवर्यमाणि। इमानि अपि नाम इदमपि उदाहरणं भवति, अथवा त्रयाणामपि विषयाणाम् अत्र एकमेकम् उदाहरणं मया स्पष्टतार्थम् उक्तं। नाम किमर्थमिदं सूत्रं वर्तते इत्येतदर्थं कानि उदाहरणानि भवन्ति। यद्यपि तत्प्रकरणे अनुपदमेव इमानि प्रकरणानि
वक्ष्यन्ते तत्र च अस्य सूत्रस्य स्मरणमपि करिष्यते। विशेषे हलन्त नपुंसकलिङ्गाधिकारे एवं खलु। अतः इति दीर्घः प्राप्तः अन्यत्र तु न भवति। अन्यत्र नाम यथा सुप्रत्ययः अस्माकं सविधे लब्धो वर्तते, तत्र सुः अस्ति, शिः नास्ति सः। तर्हि किमस्य निषेधस्य कर्तव्यम् इति चेत् नूनमेव तद्वचनं किमपि आरब्धव्यं येन अपेक्षिते प्रत्यये परतः दीर्घः स्यात्। तदर्थम् अग्रे सूत्रमत्र आरभ्यते। साक्षात् अग्रिममेव सूत्रं भवति। सौ च इत्यस्ति। सौ इति सु इत्यस्य सप्तमी विभक्तेः एकवचनान्तं पदं भवति। सौ यथा गुर्रौ इति भवति तद्वत् सौ। च इति अव्ययपदं भवति। प्रकृते इन्हन् पूषारिणां शौ इत्यस्मात् सूत्रात् परन्तु ततः पूर्वं काश्चन पङ्क्तयः व्याख्यात्रा उक्ताः, ताः अपि पठनीयाः, मया न पठिताः। अस्तु, प्रकृतमनुसरामः। येषाम् इति इत्यतः पश्यन्तु, इन्हन् पूषन् अर्यमन् इत्यन्तानाम् इत्यर्थः अङ्गविशेषणेन तदन्तविधिः। नाम एते अन्ते वर्तन्ते येषां के इन् हन् पूषन् अर्यमन्। नाम गतसूत्रविषये व्याख्यात्र यदुक्तम् अस्माभिः, मया अत्र द्रष्टुं विस्मृतम्, अतः पुनः वदन्नस्मि। नाम तद्वदन्नस्मि अधुना। सर्वनामस्थाने च सम्बुद्धौ इति सिद्धे नियमार्थम् इत्याह। नाम अयम् उपधादीर्घस्तु सर्वनामस्थाने च सम्बुद्धौ इत्यनेन एव खलु वक्तुं शक्यते। कुतः अस्य सूत्रस्य प्रयोजनम् इति चेत् शावेवेति सिद्धे सति आरभ्यमाणः विधिः नियमाय भवति। तर्हि कः नियमः अत्र? शावेवेति अर्थात् शौ एव। एवं किल, शौ परतः एव एते दीर्घं प्राप्नुयुः, एवं खलु, नान्यत्र। एवं किल, नान्यत्र शेरन्यत्र इत्यर्थः। नाम शेः नाम अयं शिः यः वर्तते, तस्मात् अन्यत्र तु न इति निषेधे प्राप्ते इति कथयति अग्रे। वृत्रहन् शब्दे हन्नित्यस्यापि शावेव दीर्घः इति नियमात् सौ परतः सर्वनामस्थाने च सम्बुद्धौ इति दीर्घे अप्राप्ते सति इत्यर्थः। एवं खलु, नाम दीर्घस्य अप्राप्तिः भवति। सौ परतः सर्वनामस्थाने च सम्बुद्धौ एवं खलु, दीर्घे अप्राप्ते, नाम तेन दीर्घः अत्र न भवति। यद्यपि सुप्रत्ययः परतः अस्ति चेदपि न भवति। कुतः? इन्हन् पूषारिणां शौ, नाम सम्बुद्धिभिन्नः सुप्रत्ययः परतः वर्तते चेदपि न भवति। कुतः? इन्हन् पूषारिणां शौ, शावेव भवति इत्युच्यते। अतः इदं सूत्रम् आरभ्यते। किं? सौ च। अस्य सूत्रस्य अस्माभिः आरम्भः कृत एव, अतः पुनः अत्र वदामि। सौ च, सौ इति सप्तम्यन्तं च इति अव्ययं पूर्वसूत्रम् अनुवर्तते इति कथयति व्याख्याता। तन्नाम इन्हन् पूषारिणां शौ इति अस्मात् सूत्रात् इन्हन् पूषार्यमणाम् इति अनुवर्तते, समग्रं न, शौ इति न। तत्र यदनुवृत्तं तच्च, नाम तत्र यद्यदनुवर्तते तत्सर्वमपि अत्र अनुवर्तते। तत्र किं किम् अनुवृत्तं? ढ्रलोपे पूर्वस्य दीर्घोणः दीर्घः इत्यनुवृत्तं तदत्रापि लभ्यते। नोपधायाः इत्यस्मात् उपधायाः इत्यनुवृत्तं तदत्रापि लभ्यते इति भावः। तदाह नाम अतः कथयति। किं कथयति? इन्नादीनाम् इति मूलं द्रष्टव्यम्। असम्बुद्धाविति मूले पश्यन्तु। इन्नादीनां नाम इन्नादयः ये परिगणिताः गतसूत्रे, तेषाम् उपधायाः दीर्घः स्यात्, तेषाम् उपधायाः दीर्घः भवेत्।
कदा असम्बुद्धौ सौकर्ये, असम्बुद्धौ इति अर्थः कुतः लब्धः तद्व्याख्याता कथयन्नस्ति। सर्वनामस्थाने च असम्बुद्धौ इत्यतः तदनुवृत्तेरिति भावः, ततः असम्बुद्धौ इति अत्र अनुवर्तते। एवं खलु। अग्रे कथयति, इन्हन् पूषा ऋणाम् इत्यस्य अयम् अपवादः, नाम गतसूत्रं यद् वर्तते तस्य अयम् अपवादो भवति इति भावः। तत्प्रबाध्यप्रवर्तते इति। येन नाप्राप्ते यो विधिः आरभ्यते स तस्य अपवादः इति उच्यते किल। एवं खलु। ततः हे वृत्रहन् इति तत्र आदौ वृत्रः इति अस्ति एव, तदनन्तरं हे वृत्रहन्, व्याख्याता हे वृत्रहन् इत्यत्र कथयन्नस्ति। वस्तुतः ततः पूर्वं वृत्रः इति प्रथमाविभक्तेः एकवचने रूपं सिद्धं भवति। तर्हि वृत्रहन्सु उपधः दीर्घः, वृत्रहान्सु हल्ङ्यादिना सोर्लोपः, न लोपः प्रातिपदिकान्तस्य इत्यनेन नकारस्यापि लोपः। वृत्रः इति रूपम् अत्र भवति उपलब्धम्। तत्र द्विवचने तु कश्चन विशेषः वक्ष्यते अणत्वविषये। तद्विषये पश्चात् कथयामि इति कृत्वा ग्रन्थकारः आदौ सम्बोधनस्य अपि रूपं कथयन्नस्ति, यतोहि तत्र अणत्वस्य प्रसङ्गः नास्ति। हे वृत्रहन् इति असम्बुद्धौ इत्यनुवृत्तेः न दीर्घः, असम्बुद्धौ इति अत्र अनुवर्तते एव, सूत्रार्थे अपि अस्माभिः पठितमेव। अतः सम्बोधने तु तत्र दीर्घो न भवति। हे राजन् इतिवत् हे वृत्रहन् इत्येव भवति। न च नकारलोपः शङ्कनीयः, कुतः नङि सम्बुद्ध्योः इति। द्विवचने वृत्रहणं, बहुवचने वृत्रहणः, ततः अग्रिमेषु अपि रूपेषु अणत्वम् अपेक्षितमिति कृत्वा तत्र कथयन्नस्ति किम्। व्याख्यातारम् आदौ पश्यन्तु। हे वृत्रहन् इति उक्तं खलु। अग्रे भिन्नपदत्वादाह एकाजिति, नाम वृत्रहन् औ इत्यवस्थायां वृत्र इत्यत्र यः त्र इत्यत्र यः रेफः तन्निमित्तीकृत्य उत्तरपदे, नाम अत्र समासे उत्तरपदं नाम भिन्नपदं यद् वर्तते हन् इति, तस्य नकारस्य अणत्वं वक्तुं न शक्यते। केन? अट्कुवाङ्मं व्यवायेऽपि। कुतः? समानपदत्वाभावात्। एवं खलु। अखण्डपदत्वं नास्ति, खण्डपदत्वम् अस्ति। पदद्वयम् अत्र वर्तते। निमित्तं पूर्वस्मिन् पदे वर्तते, नैमित्तिकम् उत्तरस्मिन् पदे वर्तते। एवं खलु। अतो न भवति। अग्रे कथयति, किमाह एकाजिति, एकाजुत्तरपदेणः। एवं खलु। तत्र हलन्तस्त्रीलिङ्गप्रकरणे अस्माभिः इदं सूत्रं पठितं, भवन्तः स्मरेयुः। एकाजुत्तरपदं यस्य तस्मिन् समासे पूर्वपदस्थान्निमित्तात् परस्य प्रातिपदिकान्तनं विभक्तिस्तस्य नस्य नित्यं णत्वं स्यात्। अतः तस्य याः अपेक्षाः वर्तन्ते ताः सर्वाः अत्रापि सन्त्येव। अतः तेन अत्र णत्वं भवति। अतः वृत्रहणम् इति णत्वयुक्तं रूपं सिद्धं भवति। तर्हि प्रथमाद्विवचने वृत्रहणम् इति भवति। बहुवचने तद् व्याख्याता कथयति वृत्रहणावित्यादि। अस्तु, इत्यादिना नाम अन्यानि अपि रूपाणि अत्र भवन्ति। तर्हि तत्र बहुवचने वृत्रहणः इति भवति प्रयोगः।
सम्बोधने तु तर्हि हे वृत्रहन्, हे वृत्रहणं, हे वृत्रहणः एवं रीत्या प्रयोगः अत्र ज्ञातव्यः। द्वितीयाविभक्तेः एकवचने वृत्रहणं मूले रूपं प्रदत्तं वर्तते, बहुवचने द्विवचने वृत्रहणम् इति च रूपं दत्तं वर्तते। द्वितीया बहुवचने तु अस्ति कश्चन विशेषः, स च विशेषः अधुना अस्माभिः वर्तते अत्र पठनीयः। समीचीनम्। एवं चेत् कोऽसौ विशेषः, व्याख्याता किं कथयति पश्यन्तु। शावेवेति नियमान् न दीर्घः, वृत्रहणो इत्यत्र सत्यं सत्यं, नाम द्विवचने तु दीर्घो न भवति। द्विवचने इत्यत्र प्रयोजनमस्ति वृत्रहणौ इन्हन्पूषार्यमणां शौ इत्यस्य। शौ एव दीर्घः भवति, सौ च इत्यनेन तु सौ परतः भवति, अवशिष्टं यत् तत्र तु इन्हन्पूषार्यमणां शौ इति निषेधः प्रवर्तत एव इति भावः। एवं किल। ततः शसारावचयल्लोपे कृते, नाम इदानीं शसादौ परतः, शसादिविभक्तिः यदा परतः भवति तत्र का व्यवस्था इत्येतस्मिन् विषये उच्यमानं वर्तते। अल्लोपे कृते न अकारस्य लोपे कृते, केन अल्लोपो नः वृत्र ह न शस्, तस्य अस् अवशिष्यते, वृत्र ह न अस्, हकारात् परतः अधुना अकारो नास्ति, तस्य लोपः कृतः, अतः तत्र सूत्रमारभ्यते, कुत्वविधायकं सूत्रमारभ्यते। यतः प्रयोगः कः अपेक्षितः, द्वितीया बहुवचने वृत्रघ्नः इति प्रयोगः अपेक्षितः, अतः सूत्रं वर्तते होहन्तेर्ण्यन्नेषु इति। व्याख्याता कथयति हः इति स्थानषष्ठी, नाम प्रथमं पदं वर्तते हः, स्थानषष्ठी नाम हकारस्य स्थाने इति भावः। द्वितीयं पदं भवति सूत्रे हन्तेः, कथयति व्याख्याता इति अवयवषष्ठी, नाम एषा अवयवषष्ठी वर्तते, नाम हन् धातुः यः वर्तते तस्य यः हकारः तस्य स्थाने इति अर्थः अत्र लप्स्यते। ङन्नेषु इत्यस्य विग्रहविषये कथयति व्याख्याता, पश्यन्तु। ञच ङच ङणौ तौ इतौ यस्य तौ ञणितौ एवं विग्रहः अस्ति प्रदर्श्यमानः। इच्छब्दः प्रत्येकं सम्बध्यते, तदेव द्वन्द्वः कृतः खलु अत्र, तत्रापि द्वन्द्व इतरेतरयोगद्वन्द्वगर्भ बहुव्रीहिः कृतः। नैव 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 सत्यं वक्तुं शक्यते, इतरेतरयोगद्वन्द्वः गर्भे यस्य बहुव्रीहेः सः अयं बहुव्रीहिः इतरेतरयोगद्वन्द्वगर्भबहुव्रीहिः भवति। अत्र पदे एव इत् इति श्रूयते खलु, यणित् यणिन्नेषु किमुक्तम्, यणित् यणिन्नेषु, यणित् अत्र अग्रे इतोपि विग्रहः अस्ति अत्र कर्तव्यः, यणितौ च नश्च एवं रीत्या अग्रे इतरेतरयोगद्वन्द्वः अपि करिष्यते। यणिन्नाः तेषु यणिन्नेषु एवं रीत्या, परन्तु अत्रापि नाम यणिन्न इत्यत्रापि पूर्वपदं यद् वर्तते, अर्थात् यणित् पूर्वपदत्वेन यणितौ इति यद् लब्धं वर्तते तत्रापि विग्रहः कथम् इति दर्शितं। तत्र च इति शब्दः यः पठितः सः प्रत्येकं सम्बध्यते, द्वन्द्वादौ द्वन्द्वमध्ये द्वन्द्वान्ते च श्रूयमाणं पदं प्रत्येकम् अभिसम्बध्यते इति न्यायात्। अग्रे कथयति ङितौ च नश्च ङिन्नाः तेषु इति विग्रहः इति।
तदेव समग्रः विग्रहः अधुना उक्तः। अन्ते तर्हि पुनः अत्र ङितौ च नश्च पुनः इतरेतरयोगद्वन्द्वगर्भः वर्तते। अतः अस्य इतरेतरयोगद्वन्द्वस्य गर्भे समासद्वयम्, इतरेतरयोगद्वन्द्वः एकः, पुनश्च बहुव्रीहिः अपरः। ट्विन् अस्ति अस्य गर्भे आङ्ग्लेन उच्यते खलु युग्मं युगलं, नाम अस्य गर्भे समासद्वयं वर्तते। तेषु इति विग्रहः अग्रे कथयति अङ्गाधिकारात् प्रत्ययत्वं ङितोर्लभ्यते इति। अङ्गाधिकारे इदं पठितमिति कृत्वा किं होहन्ते ङन्नेषु सप्तमाध्यायस्य तृतीयः पादः अङ्गाधिकारस्तु आन्तं प्रवर्तते एवं किल। प्रत्ययत्वं ङितोर्लभ्यते, नाम ङित् णित् इत्यनयोः लभ्यते प्रत्ययत्वं। कथयति चोः कुघ्ण्यतोः इत्यतः कुग्रहणमनुवर्तते, तस्मात् कुग्रहणमिति नाम कुग्रहणं तत्र भवति इति। तदाह नाम सूत्रार्थम् आह सूत्रार्थं कथयति, कथं कथयति इति पश्यामः। ङितीत्यादिना व्याख्याता तत्र इङ्गितं कुर्वन्नस्ति। ङितीत्यादिना मूले पश्यन्तु, ङिति णिति च प्रत्यये नकारे च परे, ङिति णिति च प्रत्यये नकारे च परे अर्थात् ङित् णित् प्रत्ययः। अपि च यदा नकारः परतः भवति, नाम ङित् प्रत्ययः कश्चन परतः भवति, अथवा णित् प्रत्ययः यदा परतः भवति, नकारश्च यदा परतः भवति, तदा ङिति णिति च प्रत्यये नकारे च परे हन्तेर्हकारस्य कुत्वं स्यात्। हन् धातोः यः तत्र हकारः वर्तते तस्य कुत्वं भवति। नाम अत्र अस्य हकारस्य स्थाने घकारः आगमिष्यति। ततः लोपोनः इति तु कृतमेव वर्तते, हकारात् परतः नकारस्तु अस्त्येव। अतः तत्र वृत्रघ्न अस् वृत्रघ्नस् सस्य रूपे विसर्गस्य वृत्रघ्नः इति रूपम् अग्रे साधयिष्यते। कथयति अग्रे व्याख्याता किं कथयति इति पश्यामः। कथयति हन्तेरिति स्थिपानिर्देशः हन् धातोरित्यर्थः। नाम मूले हन्तेः इक्ष्तिपौ धातुनिर्देशे धातूनां निर्देशाय पाणिनिना इक् इति कृतप्रत्ययः स्थिप इति च कृतप्रत्ययः उपयुज्यते। तद् अस्माभिः असकृत् एते धत्यूढु इत्यतः आरभ्य चिन्त्यमानमेव वर्तते। अग्रेपि तत्र तत्र चिन्तयिष्यते एव, किञ्च स्थिपानिर्देशाय अत्र महत् प्रयोजनमपि किञ्चन भवति इति। कथयति प्रकृते हकारस्य किं कथयति प्रकृते हकारस्य नकारपरत्वात् कुत्वम् एवं खलु। प्रकृते नाम अस्मिन् उदाहरणे अल्लोपोनः इत्येतदनन्तरं वृत्रः न अस् इत्यवस्थायां हकारात् परतः नकारः लभ्यते, अतः तस्य कुत्वं भवति एवं खलु। कथयति तत्र घोषवतः नादवतः महाप्राणस्य संवृतकण्ठस्य हस्य नाम हकारस्य एते बाह्यप्रयत्नाः भवन्ति। घोषः, नादः, महाप्राणः, संवृतः, हस्य तादृशः वर्गचतुर्थः घकारः। घकारोऽपि घोषवान्, नादवान्, महाप्राणवान्, संवारश्च संवृतश्च भवति। तादृशवर्गचतुर्थः घकारः एव भवति इति। नाम बाह्यप्रयत्नान् यदि पश्यामः घकारस्य तदा कथयति वृत्रघ्नः नाम तदेव द्वितीयाविभक्तेः बहुवचने अयं प्रयोगः तत्र सिद्धो भवति वृत्रघ्नः इति। अग्रेपि सन्ति अत्र प्रयोगाः अथवा नाम अस्य शब्दस्य अन्यानि च रूपाणि यानि वर्तन्ते तानि अपि रूपाणि अस्माभिः अत्र साधयिष्यन्ते, परन्तु तेषां साधनम् अग्रिमे पाठे प्रवर्त्स्यति। अद्यतनपाठः अत्रैव उपसंह्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च हलन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे
अयं 20तमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।